त्रय प्रार्थना। येनाक्षर समाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तम् अस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। ओम नमः पाणिनिकात्यायन पतञ्जलिभ्यः शब्दविद्या संप्रदाय प्रवर्तकेभ्यो मुनिभ्यो महद्भ्यो गुरुभ्यः। We will continue the Upadayah Dirgha Prakaranam with 8 to 77. Halicha पूर्वोरुपधायाः दीर्घयिकः इति अनुवर्तते। हलिच परतः रेफ बकारान्तस्य धातोः उपधायाः युको दीर्घो भवति। इतः पूर्वं पदस्य इति अनुवृत्तम्। अत्र पदस्य इति न अनुवर्तते, अपदान्तार्थम् अयम् आरम्भः। अस्य सूत्रस्य आरम्भः अपदान्तार्थम्। उदाहरणं वदामः। आङ्गपूर्वक स्त्रूयिन् आच्छादने इति क्रियादिधातुः उभयपदी, स्तृणाति स्तृणीते इति लट् रूपद्वयम्, कवरिंग अप इत्यर्थः। आ stru plus ta. We have taken up this ta prachaya in order that after the dhatu hal will come. So ruta it dhatoho iti 7-100 sutrena ऋकारस्य इकारादेशः भवति, रपरत्वेन आगच्छति. So it becomes ir. So astru will become astir. Tasmat तदाभ्याम निष्ठातो नहा इति नत्व सूत्रेण अकारस्य रदाभ्याम निष्ठातो नहा इति निष्ठा तकारस्य सूत्रेण 8-42 सूत्रेण तकारस्य नकारः भवति, नत्वं च भवति। प्रकृत सूत्रेण हलिच इति इकारस्य दीर्घो भवति। अस्तीर्णम् अत्र स्थिर इति इकारस्य स्थिर भवति। अस्तीर्णम्, अस्तीर्णम् मीन्स फुल्ली कवर्ड इत्यर्थः। एवमेव वि उपसर्ग पूर्वक स्त्रु आच्छादने इति धातोः एवमेव प्रक्रियया विस्तीर्णम् इति रूपं भवति। विस्तीर्णं मीन्स एक्सटेंडेड इति अर्थः। Now this we have finished रेफान्त धातोः उदाहरणं. Now we will take up वकारान्तस्य धातोः उदाहरणं. दिव क्रीडादिषु इति धातुः। अत्र दिव एतद् दिवादिगणे वर्तते। स्यन् विकरणः। दिव प्लस स्यन् प्लस ति लट्लकारे प्रथमपुरुष एकवचनम्। अत्र दिव प्लस या प्लस ति इति स्थिते, बिकॉज दट या इज हल, दिव वकारान्त धातोः उपधा इकारः तस्य दीर्घो भवति। दीव्यति इति रूपं भवति। दीव्यति मीन्स he plays the game of dice इत्यादि। एवमेव शिवु तंतु संताने, तंतु संतानं नाम वीविंग द क्लॉथ। शिवु प्लस स्यन् प्लस ति उपधायाः दीर्घः सीव्यति इति रूपं भवति। Then
Now some counter examples. एतत् कार्यं धातोः इत्येव. For example, if that particular word is not dhatu but vakarantam, then this sutram will not apply. Divam icchati ityarthe. Divam means swargam. Swargam icchati ityarthe. Upa atmanah kyach iti 318 sutrena ichhayam kyach prachayah. Kyach means ya. So द्युब् प्लस या प्लस ति इति रूपं भवति. त्यजन्त रूपम्. अत्र दिव्यति इति रूपं भवति. दिव्यति धातुः नास्ति. एतद् पदं दिवम् इति द्वितीया एकवचनं पदं. That is why here उपधा इकारस्य दीर्घो न भवति. दिव्यति इति रूपं भवति. Another example, चतुरः इच्छति इति चतुर शब्दात् चचि प्रत्ययः. चतुर प्लस या प्लस ति. अत्रापि चतुर्यति इति रूपं भवति. यकारात् पूर्वं रेफात् पूर्वं उकारस्य तु इत्यस्य उकारस्य दीर्घो न भवति. Then another counter example is ikah ityeva. If the upadha is ika, then it will be applying. Otherwise, it will not apply. For example, smru chintayam iti dhatu. Tasmat bhave yak prachayah. Smru plus yak plus te. Smru ya te. Then, etad gune गुणो अर्ति संयोगाद्योः इति 7429 सूत्रेण गुणः भवति. सामान्यतया अत्र गुणस्य निषेधः वर्तते. बिकास् इट इज फॉलोड बाय यक्. यक् इज कित् इति निषेधो भवति. किन्तु एतत् 7429 सूत्रेण गुणस्य निषेधस्य निषेधः. So it becomes guna. Then smru becomes smar. Smaryate iti rupam bhavati. Another example is bhu sattaya. Tasmat acho yat iti 3197 sutrena krutya prachayah. Yat iti kritya prachayah. So it becomes bhu plus ya. Then sarvadhatuka ardhadhatukayoh iti उपधा भू उकारस्य गुणः भवति. So it becomes भोय. अवादेशः भव्यम् इति रूपं भवति. This is started. This sutram has been started to cater to the apadanta vishayah. Then the next sutram 8 to 78 upadhayam cha. धातोः पूर्वोरुपधायाः दीर्घइकः हलि इति सर्वमपि पूर्वस्मात् सूत्रात् अनुवर्तते. अत्र उपधायाः इकः अपि दीर्घः भवति इति तात्पर्यम्. धातोः उपधाभूतौ यौ रेफवकारौ हल्परौ तयोः उपधायाः इकः दीर्घः भवति. पूर्वं रेफात् उपधा एव स्वीकृतम्. अत्र हल्परौ रेफवकारौ तस्मात् उपधा भूतः तस्यापि इकारस्य इकः दीर्घः भवति इति सूत्रम्. Then this is to be understood point wise. I will give an analysis of this vritti. The dhatu we are taking, tad
अरेफ वकारान्तः भवेत्. धातु शुड बी अरेफ वकारान्तः. यतः रेफ वकारान्त धातु विषयकस्य दीर्घत्वं पूर्वेणैव सूत्रेण सिद्धम्. अतः अस्मिन् उदाहरणम् अरेफ वकारान्तः धातुः स्वीकरणीयः. The second point is धातौ रेफ वकारौ उपधाभूतौ स्याताम्. The refa and vakara, that should be the upadha of the dhatu. Then the third point is धातौ रेफ वकारभ्यां परः हल स्यात्, because hali is anuvartate. So another fourth point is उपधायाः रेफात् वकारात् वा पूर्वम् इक् स्यात्. पूर्वसूत्रवत् व्याकरणकार्यं भवति, इकः दीर्घत्वं भवति. We'll take up examples in detail. पुर्च्छा इति धातु, but removing the its, the nijarupam of the dhatu is purcha. So this is purcha iti refah atra upadha bhavati. Chakarah chakaranta dhatu, the refa is upadha atra. Purcha kautilye ityarthe. एतद् भाजि गणस्थ धातुः परस्मैपदी पूर्च्छति इति रूपं भवति. What is the meaning of this kautilya? Kautilya means vakratvam, crookedness. Crookedness of what? Manaha va akrutiruva. The shape is crooked, the shape of the being is crooked, or the is mana. Mana is the mind is crooked. So in that fashion we have to take the meaning. So purcha iti dhatuः tasmat taprachayah idagamo bhavati. Purch plus e plus ta. Atra purch plus e plus ta itukte atra prakrita sutrena रेफात् पूर्वस्य उकारस्य दीर्घः ऊर्च्छितः इति रूपं भवति. That is taprachayant रूपम्. Purchi, another example. Purchi idagama sahita tas luti pradhama purusha ekavachanam. So purchi plus it plus tas. Tasmat da is ditvam. Ditvat ter lopaha. So after doing all these karyas, it becomes ukarasya prakuta sutrena dirgha urchita iti rupam bhavati. This is lut rupam. Lut prathama purusha ekavachanam. Lut means anadyatana bhavishyat prathama purusha ekavachanam. Then we will take up a second dhatu with refa as the upadha, chakaranta. Murcha. So the nijarupam will be murcha. The nijarupam will be murche. This is moha samuchrayayoho, getting intoxicated, or samuchraya means growing oneself. So to become unconscious or faint or growing ichartha. Parasmaipadi murch plus idagama sahita taprachayah. Then it becomes ita. Murchi plus ita. Ukarasya dirghatvena prakuta sutrena murchita iti rupam bhavati. Then if it is taken as lut lakara prathama purusha ekavachanam, tatra murch plus e plus idagam sahita tas. Atrapi murchita ukarasya dirghatvena murchita iti rupam bhavati. Lut lakare prathama purusha ekavachanasya. Then we will take up the example of upadha vakaranta dhatu. Urvi himsarthaha. The nijarupam of the dhatu is urva. Himsarthaha.
वादिगणस्थधातुः परस्मैपदी उर्वति इति रूपं भवति। उर्व प्लस इडागम सहित लुट् प्रथम पुरुष एकवचनम् उर्व इट् तास् डा उकारस्य दीर्घः ऊर्विता इति रूपं भवति। Another example of उपधा वकारान्त धातु धुर्वी हिंसार्थः. The nijarupam of the dhatu will be dhurv. Vadiganastha dhurvati iti rupam bhavati. Atra dhurv plus lut prathama purusha ekavachanam. Idagama sahita tas plus udda. Ukarasya dirgha dhurvita iti rupam bhavati. Then etasyapi hali ityeva bhavati. That means upadha dhatohu upadha bhuta repasya pakarasya va hal bhavet. Yadi ach bhavati tatra sutram na anveti. Udaharanartham ri, chi, chiri, jiri, dash, dhru, himsayam. Yete 6 dhatus. All the dhatus are himsartha. Vadiganastha, Swadiganastaha, Rinoti, Chunoti, Chirinoti, Jirinoti, Dashnoti, Drinati, iti latrupani bhavanti. Tasmat, Upadha Repa, you will take up Chiri dhatu. Etad Ikaranta dhatu, Repa Upadha. So, Chiri plus Chakarat parasya ikarasya atra dirgha na bhavati. Why? Because Chiri iti repadanantaram ikaraha vartate. Hal na vartate iti kutva Chakarat parasya ikarasya dirgha na bhavati. Chirinoti iti rupam bhavati. Evameva jiri dhatuhu atrapi chakarat parasya ikarasya dirgho na bhavati. Why? Because it is after repa ikara is following, not hal. So this becomes jirinoti. Then a question arises. Iha kasmat na bhavati iti prashnam krutam. Kutra ri gatau iti. Ri gatau or gati reshanayoho. Kriyadi ganastha parasmaipadi rinati. Atra ri iti dirgha ikarantasya dhatu litlakare prathama purusha dvivachanam udaharanam. Prathama purusha dvivachanam atusiti prachayah. Ri iti dvitvam bhavati. Ri atus. Abhyasasya hrasvaha bhavati. Ri plus ri atus. Ri atus iti atra riyatus bhavati. Yanadeshena. So atra ri iti abhyasat param repa yakara and then atus. Atra yanadeshena angam repa yakaranta has become. It has become angam has become repa yakaranta. Atra upadha repa halparam yakara paraha repat purvasya ikara yakara paraha halparaha iti upadha repa halparaha asti iti krutva ikarasya dirgha bhavet kila prakuta sutrena iti prashnah. Kintu na bhavati. Karanam yanadeshasya sthanivatvat asiddhatvat cha bahiranga lakshanattvena alparaha repa na bhavati.
स्थानिवद्भावः अचः पूर्वस्मिन् पूर्वविधौ इति 1156 सूत्रेण प्राप्तं। नपदान्त निर्वचन वरेयलोप स्वर सवर्णानुस्वार दीर्घ जश्चर विधिषु अचः पूर्वस्मिन् पूर्वविधौ इति 1157 सूत्रेण स्थानिवत् न भवति। अपरं च बहिरंगत्वं यणादेशस्य प्रत्ययाश्रितत्वात् दीर्घत्वस्य तु अन्तरंगत्वं प्रकृत्याश्रितत्वात् असिद्धं च बहिरंगम् अन्तरंगे इति दीर्घत्वे कर्तव्ये यणादेशस्य सिद्धत्वात् रेफवकारौ हल्परौ न भवतः। अतः दीर्घस्य प्राप्तिः अत्र न भवति। एवमेव री प्लस लिट् प्रथम बहुवचनं रिर्युः इति रूपं भवति। अत्रापि री इत्यस्य री इति अभ्यासस्य ह्रस्वत्वं रिर्युः। वि गत्यादिषु अदादिगणः परस्मैपदी वेति इति रूपं। तस्मादपि लिट् प्रथमपुरुष द्विवचनं विव्यतुः इति भवति, बहुवचनं विव्युः इति भवति। Then another example, चतुर् शब्दात् उप आत्मनः क्यचिति क्यच् प्रत्ययः। चतुर् इति आत्मनः चत्वारि इच्छति इति अर्थे। चतुर् प्लस या क्यच् प्रत्ययः यजन्त धातुः। तस्मात् लुट् प्रथम पुरुष एकवचनं चतुर्य प्लस इट् सहित तास् चतुर्यिता इति रूपं भवति। और यू कैन टेक तृचि प्रत्ययान्तः, तदपि एतदेव रूपं भवति चतुर्यति इति। अत्रापि बहिरंगलक्षणत्वात् अतो लोपस्य धातोः उपधाभूतः रेफः न भवति। देन् अत्रापि उकारस्य दीर्घः न भवति। अनदर एग्जाम्पल, प्रतिदिवन् इति शब्दः प्रतिदीव्यति इत्यर्थे। प्रतिदीव्यति इत्यर्थे उनादि कनिन् प्रत्ययः। तृतीय एकवचने तस्य रूपं प्रतिदिवन् प्लस् टा। अल्लोपो अनः इति अकारलोपो भवति। दट इज बिकॉज ऑफ 6:434 प्रतिदिवुन प्लस् आ। अत्र प्रतिदिवुना इति रूपं भवति। अत्र अल्लोपस्य स्थानिवद्भावः भवति। नपदान्त दुर्वचन इति तस्य प्रतिषेधः। अतः प्रतिदिवन् प्रतिदिवुन इति शब्दः अस्य वकारः उपधा तत् हल्परं दट मीन्स नकार परं वर्तते इति कृत्वा तेन पूर्वस्य इकारस्य दीर्घः भवत्येव। प्रतिदीवुना इति रूपं भवति। असिद्धं बहिरंगमन्तरंगे इति एतत् परिभाषा तु अत्र न आश्रयितव्यम्। Now we take up the next sutra. न भ पुरुषुराम रूपधायाः दीर्घोइकः इति सर्वम् अनुवर्तते। अत्र सूत्रस्य संधि विभागं कुर्मः। न दट इज निषेध सूत्रम्। भा मीन्स यचिभं यत्र एतत् अंगं भसंज्ञकं भवति। कुर् छुर् तस्मात् आम आम इति षष्ठी बहुवचन प्रत्ययः। So the वृत्ति runs like this. रेफ वकारान्तस्य अस्य कुर् छुर् इति एतयोश्च उपधायाः इकः दीर्घः न भवति इति निषेधसूत्रम्। उदाहरणं ध्रुवं धुरं वहति। धुरं नाम भारं। धुरं वहति इति अर्थे
धुरं वहति भारं वहति इत्यर्थे धुरो यड्ढकौ इति 4477 सूत्रेण यत् प्रत्ययः धुर् प्लस यत्, then this becomes because of this nishedha ukarasya dirghah na bhavati dhuryaha. This is repah ante vartate, धातोः अन्ते वर्तते, उकारः उपधायां वर्तते. Because this is followed by yat pratyayah, यचि भम इति दुर् इति भसंज्ञकं भवति. सूत्र अनुसारं भसंज्ञकस्य उकार उपधायाः उकारस्य दीर्घस्य निषेधः. So this becomes धुर्यः. धुरि साधुः इत्यर्थे तत्रापि धुरो यड्ढकौ इति यत् प्रत्ययः, तत्रापि धुर्यः इति धुरो यड्ढकौ इति यत् प्रत्ययः, तत्रापि उकारस्य दीर्घः न भवति. Because this is followed by yat and this becomes bhasanjakam. So धुर्यः इति रूपं भवति. Then another example, कृ धातोः विधिलिङ्ग. So this तनाद तुय्भ्यः उहु इति 3179 सूत्रेण अत्र उ इति विकरणम्. So कृ प्लस उ प्लस यासुट्, तस्मात् त इतश्च इति ति इत्यस्य त भवति. So अत्र धातोः गुणः भवति. Because it is followed by विकरण प्रत्यय, that becomes guna. So kru becomes kar. Kar plus u plus yasut plus t. अतः उत् सार्वधातुके इति 6410 सूत्रेण उत्वं भवति. So अकारस्य उत्वं. कुर् ये च इति 6419 सूत्रेण उकार लोपः भवति. So कुर्यात् इति रूपं भवति. अत्र प्रकृत निषेध सूत्रेण उपधा उकारस्य दीर्घः न भवति. Then another shabda we will take from sutram, chura chedane sudadi dhatuhu parasmaipadi churati, cutting, meaning is cutting. Chur plus asishi ling, dhur plus this is because asishi ling there is no vikarana pratyaya. Dhur plus yasut plus t. Then yasut, it is followed by yasut. So here dhuryas plus t. Skoh samyogadyoh iti sakarasya lopah dhuryat iti rupam bhavati. Dhuryat iti rupam bhavati. Purvavat ukarasya dirghasya nishedhah. Halicha ruvodupadayaah dirghayikah iti 77 सूत्रेण दीर्घत्वं प्राप्तं, तस्य प्रतिषेधः अमुना सूत्रेण. Then रेफवकाराभ्यां भविशेषणं किमर्थं कृतं सूत्रे इति प्रश्नः. प्रतिदिवन् इति शब्दस्य तृतीय एकवचने टा इत्यत्र प्रतिदिवन् प्रतिदिव् इति वकारान्तः असंज्ञकं नास्ति इति कृत्वा अत्र दीर्घस्य निषेधः न भवति. प्रतिदीव्ना दीर्घस्य निषेधः नास्ति. दी becomes दी. प्रतिदीव्ना, प्रतिदिवन् प्लस ए चतुर्थी एकवचनं प्रतिदीव्ने, अत्रापि दीर्घस्य निषेधः नास्ति. Now we will go to the next sutram 8 to 80. Adaso aser dadu domaha. It contains two statements. Atra sandhi vibhaga kriyate. Adasaha adashabdasya ityartha. Asehe
असेः मीन्स असकारान्तस्य वर्णस्य दात् दात् परस्य उ इति आदेशः दात् परस्य उ इति उवर्णादेशः दः मह that means dakarasya makaradesha. So with this sandhi vibhaga and with this anvaya, this vrutti will be like this. Adasaha asakarantasya varnasya dat parasya uvarnadesha bhavati dakarasya makaradesho bhavati. So here dat parasya uvarnadesha iti prasamam vakyam द्वितीयं वाक्यं दकारस्य मकारादेशः इति. So the do will become da parasya uvarnadesha. So after da uvarna and da becomes ma, so it becomes mu. Udaharanam. The first udaharanam adasiti sakaranta sarvanama shabdaha. That ityartha. तस्य पुल्लिंगे द्वितीयायाम् एकवचन रूपम् उदाह्रियते. अदस् द्वितीय एकवचनम् अम्. अत्र because this is sarvanama and it is within the yadadi varga, yadadinam aha vibhaktau iti 7-102 sutrena अत्र antyasya sakarasya akaradesho bhavati. So that becomes ada plus a. Ato gune iti 6197 sutrena atra savarna dirgham badhitva pararupam agachyati. Ada plus a iti sthite, that becomes ada. Now after ada am iti prachayah dvitiya ekavachanam. Ami purvaha iti 6113 sutrena पूर्व रूपम भवति. अदा प्लस अम्. सो पूर्व रूपे रूपत्वे अदम् इति शब्द रूपम भवति. प्रकृत सूत्रेण दकारात् उकारादेशः. नौ हियर अदम् इत्यत्र दकारात् अकारः वर्तते, तस्य अकारस्य उकारादेशः. सो इट बिकम्स दु. दकारस्य मकारादेशे कृते that becomes ma. So this becomes the varna da will become mu. Amum iti rupam bhavati. Adas shabdasya dvitiya ekavachanam. Then adas shabdat dvitiyayam dvivachanam. Dvitiya dvivachanam au iti prachayah. Adas plus au. Yatha purvam yadadi atvam. Ada plus au. Then ato gune iti padarupam. Ada plus au. Vruddhi padau iti rupam. Prakuta sutrena dakarat parasya aukarasya ukaradesha. Then here aukarasya ukaradesha iti krutve aukaraha dirgha varnaha. So ukaradesho api dirghaha bhavet. So ukaraha bhavati matra pramanat. Dirghasya ukarasya dirgha ukaradesha. Dakarasya makaradesha. So this becomes adau will become amu iti dirgha rupam. Then dvitiyayam bahuvachanam. Adas plus syas. Syas means us. Atrapi vibhaktau chadadi atvam. Chadadi atve krute pararupam. Ada ada plus a pararupam ada. Ada plus as. Prathamayoh purva savarnaha iti 6112 sutrena purva savarna dirgha adas iti bhavati. Tasmat shasoh nah pumsi iti 6103 sutrena sakarasya nakaradesho bhavati. Adan iti rupam bhavati. Prakruta sutrena dakarat parasya akarasya ukaradesha. Dakarasya makaradesha. So it becomes amun iti.
आकारस्य उकारादेशे आकारः दीर्घः इति कृत्वा मात्रा प्रमाणात् ऊकारः भवति आदेशः अमून् इति रूपं भवति and then the fourth example is तृतीयायाम् एकवचन रूपम् अधशब्दात् टा चदादि अह अत्वं पररूपम् अध प्लस् टा भवति आंगो न अस्त्रियाम् इति 7320 सूत्रेण टा इत्यस्य ना इति आदेशो भवति अदना इति रूपं भवति प्रकृतसूत्रेण दकारानन्तरवर्तिनः अकारस्य उकारादेशः and then दकारस्य मकारादेशः तो अमुना इति रूपं भवति तृतीय द्विवचन रूपम् अधस्तु प्लस् भ्याम् पूर्ववत् सर्वाणि कार्याणि भवन्ति अध प्लस् अ तदादि अत्वम् अध प्लस् अ पदरूपम् अध प्लस् भ्याम् इति स्थिते because it has become akarantah, the angam has become akarantah ato dirgho yai iti 7301 sutrena dirgho bhavati adabhyam iti rupam bhavati prakruta sutrena takaranantaravarti akarasya ukaradeshah because of dirghatvam and then dakarasya makaradeshah so amubhyam iti rupam bhavati and then having given these examples we will raise some questions aseriti kim iti question asakarantasya adashabdasya ityuktattvena atra अदः इच्छति इत्यर्थे उप आत्मनः क्यच् इति सूत्रेण 318 सूत्रेण क्यच् प्रत्ययः so here अदस् प्लस या प्लस ति अदस्यति यजन्त धातुः तस्मात् ति अदस्यति अत्र अदस् शब्दः अकारान्तः इति कृत्वा प्रकृतसूत्रं न अन्वेति सो अतः दकारस्य मकारादेशः दकारानन्तरवर्ती अकारस्य उकारादेशः इति कार्याणि न भवन्ति अदस्यति इति रूपं भवति नौ अत्र महाभाष्यवाक्यम् एकं स्मरणीयं भवति महाभाष्यवाक्यं किम् इत्युक्ते अदसः अनोस्रे इति वक्तव्यम् अनोस्रे what is the sandhi vibhaga na osrah that means okara sakara rephanam pratishedah na iti pratishedah okara sakara adashabdat okara sakara rephanam pratishedah bhavati iti mahabhashya vakyam. We will take up that vakyam and take up some examples. अदशब्दात् सप्तमी द्विवचनम् अत्र सप्तमी द्विवचनम् ओस् ओकारः सकारः अदस् प्लस् ओस् इति स्थिते अत्र तेषां प्रतिषेधो भवति as per the महाभाष्यवाक्यं so अदस् इति शिष्यते अदस् प्लस् अत्र इति संधिकरणे अदो अत्र will be the sandhi because sakarasya rutvam utvam cha utvena गुणः अदोत्र इति रूपं भवति एवमेव अदस् प्लस् कुलम् अत्र सकारस्य रुत्वम् अदर् कुलम् रुत्वस्य विसर्गः अदः कुलम् दट् फैमिली इत्यर्थः उपरि उदाहरणार्थं केचित् सूत्रम् एवं वर्णयन्ति अह सेर्यस्य तो अयम् असि यत्र सकारस्य अकारः क्रियते तेन यदादि अत्वविधाने एतद् अन्यत्र न भवितव्यमेव इति अत्र निश्चयः भवति then in the case of अदस् शब्दे अस् इति भागस्य
अद्रि आदेशे कथं भवति रूपम् इति प्रश्नः। अद्रि आदेशः कथम् आगच्छति? अदस् इति सर्वनाम्नः अद्रि इति टेः अद्रि इति आदेशः। अदस् इति सर्वनाम्नः अद्रि इति आदेशे सति एतेन सूत्रेण कानि कार्याणि भवन्ति इति वर्णयन्ति। अत्र अद्रि इति अदस् शब्दस्य अद्रि इति आदेशः कस्मात् भवति, केन सूत्रेण भवति? विश्वग्देवयोः च तेः अद्रि अञ्चतौ व प्रत्यये सर्वनाम्नः इति 6392 सूत्रेण अदस् शब्दात् टेः, that means a T of अदस् इति अस्, तस्य स्थाने अद्रि आदेशः अत्र एतेन सूत्रेण उक्तः। वप्रत्ययान्तस्य अञ्चतेः धातोः वा इति, अत्र वा इति प्रत्ययः, there is no pratyaya with va, that indicates क्विन् प्रत्ययः। क्विन् प्रत्ययस्य निर्देशः वा इति कृतम्। क्विन् प्रत्ययस्य विधानसूत्रं किं? 3259 ऋत्विग् ददृक् स्रग्धि गुस्निग् अञ्चु युजि कृञ्चाञ्च इति 3259 एतद् विधानसूत्रं क्विन् प्रत्ययस्य। Now we will take up this pratyaya of अदस्। अदस् अंचि तस्मात् क्विन्, टी is अस्, अस् इत्यस्य अद्रि आदेशः। सो अद्रि आदेशेन अद् अद्रि अंच प्लस क्विन् भवति। क्विन् प्रत्ययस्य कुः, अत्र अंच इत्यस्य अनुनासिकस्य लोपः अनिदितां फल उपधायाः निति इति 6425 सूत्रेण। So the रूपं will be अद् अद्रि अच् क्विन्, अंच will become अच् after अनुनासिक लोप। अद् अद्रि अच् क्विन्, चोः कुः, अद् अद्रि अंग, तस्मात् विभक्तौ प्रकृत सूत्रेण तकारात् उकारादेशः, तकारस्य मकारादेशः। So the final रूपं will become in एकवचनम् अमुमुयं, in द्विवचनम् अमुमुयञ्चौ, बहुवचनम् अमुमुयञ्चः इति त्रीणि रूपाणि एतत् शब्दस्य अद् अद्रि अंग इति शब्दस्य रूपाणि भवन्ति। Then कृपु सामर्थ्ये इत्यस्य अत्यन्तं कल्पते इत्यर्थे यङ् प्रत्ययः। कृप् प्लस् या यङ् प्लस् ते, यङ् प्रत्यये द्वित्वं भवति, द्विर्वचनं भवति। कृप् कृप् प्लस् या प्लस् ते, उरत् इति अभ्यासस्य ऋकारस्य उकारादेशः रपरत्वं। So it becomes कर्प अकार उकारस्य अकारादेशः रपरत्वं, कर्प कृप्यते। अत्र हलादिशेषः इति कर्प will become का, का कृप्यते। रीङ् रुदुपधस्य च अभ्यासस्य यङ्लुकोः इति अनुवृत्तौ रीङ् रुदुपधस्य च इति सूत्रेण अत्र का इति अभ्यासस्य का इत्यनन्तरं रीङ् भवति। रीङ् मीन्स् री, करीकृप्यते इति रूपम्। कृपो रो लः इति 8 to 18 सूत्रम्, उभयोरपि लत्वं भवति। कुहो चुः इति अभ्यासकार्यं। So this becomes finally चलीकृप्यते इति रूपम्। चलीकृप्यते इति अत्र लत्वं भवति। ये तु परिभाषाम् आश्रयन्ति
का परिभाषा अनन्त्य विकारे अनन्त्य सदेशस्य इति परिभाषां ये आश्रयन्ति तेषां मतेन अन्त्य सदेशस्य भवितव्यम्. So that becomes अदमुयं एकवचने, अदमुयञ्चौ द्विवचने, अदमुयञ्चः इति बहुवचने. येषां तु चदाद्यत्वविषये एव मुत्वेन भवितव्यम् इति दर्शनं भवति, सूत्रस्य दर्शनं भवति. तेषाम् अत्र न भवितव्यम्. अदद्र अदद्र्यङ् एकवचने, अदद्र्यञ्चौ द्विवचने, अदद्र्यञ्चः इति बहुवचनम्. Then another question arises. दात् इति किमर्थम् उक्तं सूत्रे? किमर्थं दात् इति उक्तम् इत्युक्ते अलो अन्त्यस्य मा भूत् इति. फॉर एग्जांपल अमुया अमुयोः इति रूपद्वयं मा भूताम् इति उद्देशेन अत्र दात् इति अत्र दकारात् दात् इति पंचमी विभक्तिः अत्र उपयुक्ता आसीत्. नौ द नेक्स्ट सूत्रम् 8 to 81. एत ईद बहुवचने अदसः दात् दोमः इति सर्वम् अनुवर्तते पूर्वस्मात् सूत्रात्. एकारस्य ईकारादेशो भवति इति अत्र नूतनं कार्यं बहुवचने एव. अन्तिविभागः एतः, एतः मीन्स् एकारस्य, ईत् ईकारादेशः भवति बहुवचने. बहुवचने मीन्स् बहुषु इत्यर्थे. अदशब्दस्य दकारादुत्तरस्य एकारस्य ईकारादेशो भवति. दकारस्य मकारादेशः बहुवचने भवति, बहूनाम् अर्धानाम् उक्तौ भवति. उदाहरणम् उच्यते. We have to take the उदाहरणं where एकारः भवति अदशब्दस्य. अदस् प्लस प्रथमा बहुवचनम् अदस् प्लस जस्, जसस्सी इति सर्वनाम्नः 7:1:17 सूत्रेण अत्र जस् इत्यस्य शी इति आदेशः. शी मीन्स् ई, शकारः इत्. अदस् प्लस ई अत्र चदाद्यत्वं, चदादीनाम् अह इति विभक्तौ अत्वं भवति. सकारस्य अत्वं. पुनः पररूपम् अतो गुणे अद इति रूपं भवति. अत्र अद प्लस ई भवति. अद प्लस ई गुणसन्धि अदे. अत्र दकारात् परम् एकारः वर्तते. प्रकृतसूत्रेण एकार दकारात् परस्य एकारस्य ईकारादेशो भवति. So and दकारस्य मकारादेशो भवति. So it becomes ade will become ami. Then another example, adas shabdat tritiya vibhakti bahuvachan. Adas plus bis tadadinam aha vibhaktau. Ada a bis pararupam ato gune pararupam. अद भिस्. बहुवचने झलि एत् इति 7303 सूत्रेण अत्र अद becomes अकारान्त अंगम. So this बहुवचने झलि एत् इति सूत्रम् अन्वयति. So एति एकारे कृते अदे भिस् इति रूपं भवति. तकारात् परस्य एकारस्य ईकारः प्रकृतसूत्रेण तकारस्य मकारः. So that this becomes amibhihi iti rupam. Then adas plus chaturdhi panchami bahuvachanam. Adas plus bhyas chadadinam aha ada a pararupam ada ada plus bhyas bahuvachane jali et adebhyas ekarasya itvam and dakarasya makarah amibhyah iti rupam bhavati. Adas plus षष्ठी बहुवचनम्. अदस् प्लस आम. आमि सर्वनाम्नः सुट् इति 7:152 सूत्रेण आम
तत्पूर्वं सकारः भवति चुडागमः सो अद् प्लस सु प्लस आम् बहुवचने झलि एत् अद् प्लस साम् इति स्थिते अकारात् एकारादेशः अदे साम् प्रकृतसूत्रेण तकारात् परस्य एकारस्य ईत्वं दकारस्य मकारः सो अमीसाम् सकारस्य सकारादेशः आदेश प्रत्यययोः इति सूत्रेण अमीषाम् इति रूपं भवति अदस् प्लस सप्तमी बहुवचनम् अदस् प्लस सु इति स्थिते तदादीनाम् अह पररूपम् अद प्लस सु बहुवचने झलि एत् अदे प्लस सु एकारस्य ईत्वं दकारस्य मकारः अमीषु इति रूपम् so with these two sutras we have finished all the rupams of other shabda all vibhakti rupani so सूत्रस्य बहुवचने इति शब्दः अर्धनिर्देशः न तु पारिभाषिकस्य so पारिभाषिकं किं भवति what is the अर्धनिर्देशः बहुषु बहुवचनम् इति बहूनाम् उक्तिः this is the meaning of bahutvam and then पारिभाषिक बहुवचनं तु किं भवति जस् इति यदि एतद् स्वीक्रियते पारिभाषिक बहुवचनं नाम जस् इति स्वीक्रियते अमी इति न रूपं स्यात् रूपम् अमी इति रूपं न स्यात् सी इति पारिभाषिक वचनं नास्ति इति कृत्वा so with this we have finished the sutram now in this chapter up to this 80 to 81 sutram sadharana karyani uktani तानि सर्वाणि व्याख्यानं कृतं तेषां सर्वेषां व्याख्यानं कृतं then अनन्तर सूत्राणि स्वरविषये भवन्ति आपाद समाप्ति पर्यन्तम् अनन्तर सूत्राणि स्वरविषये भवन्ति तानि इदानीं न स्वीकुर्मः then we will go to the 8th chapter 4th pada third pada we will go to the third pada so with this we will end up this lesson om sahana vavatu sahanau bhunaktu सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ओम शांति शांति शांति